लक्ष्मी नृसिंह पञ्चरत्नस्तोत्रम्। त्वत्प्रभुजीवप्रियमिच्छसि चेन्नरहरिपूजां कुरु सततं। प्रतिबिम्बालङ्कृतिधृतिकुशलो बिम्बालङ्कृतिमातनुते। चेतो भृङ्गभ्रमसि वृथा भव मरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंहानगपदसरसिजमकरन्दम्। शुक्तौ रजत प्रतिभा जाता कटकाद्यर्थसमर्था चेत्। दुःखमयी ते संसृतिरेषा निर्वृत्तिदाने निपुणः स्यात्। चेतो भृङ्गभ्रमसि वृथा भव मरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंहानगपदसरसिजमकरन्दम्। आकृतिसाम्याच्छाल्मलिकुसुमे स्थलनलिनत्वभ्रममकरो। गन्धरसाविह किं विद्येते विफलं भ्राम्यसि वृषविरसेऽस्मिन्। चेतो भृङ्गभ्रमसि वृथा भव मरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंहानगपदसरसिजमकरन्दम्। स्रक्चन्दनवनितादीन् विषयान् सुखदान् मत्वा तत्र विहरसे। गन्धफली सदृशा ननु ते मि भोगानन्तरदुःखकृतः स्युः। चेतो भृङ्गभ्रमसि वृथा भव मरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंहानगपदसरसिजमकरन्दम्। तव हितमेकं वचनं वक्ष्ये शृणु सुखकामो यदि सततं। स्वप्ने दृष्टं सकलं हि मृषा जाग्रति च स्मर तदवदिति। चेतो भृङ्गभ्रमसि वृथा भव मरुभूमौ विरसायां। भज भज लक्ष्मी नरसिंहानगपदसरसिजमकरन्दम्। पदसरसिजमकरन्दम्। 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 इति श्रीमच्छङ्कराचार्यप्रणीतं लक्ष्मी नृसिंह पञ्चरत्नस्तोत्रं सम्पूर्णम्।